आदित्याय च सोमाय मंगलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं। सूर्याय नमः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मकुटभूषणं। चन्द्राय नमः। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। कुजाय नमः। प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। बुधाय नमः। देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं। गुरवे नमः। हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। शुक्राय नमः। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तन्नमामि शनेश्चरं। शनेश्वराय नमः। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। राहवे नमः। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। केतवे नमः। इति व्यासमुखोद्गीतं यः पठेत्सु समाहितः दिवा वा यदि वा रात्रौ विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुःस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं। ग्रहनक्षत्रजाः पीडास्तस्कराग्निः समुद्भवाः ताः सर्वा प्रशमं यान्ति व्यासो ब्रूते न संशयः। नवग्रहदेवताभ्यो नमः। ఈ స్తోత్రాన్ని ప్రతిరోజు ఉదయం లేదా రాత్రి కనుక చదివినట్టయితే ఎటువంటి భయ ఆందోళనలు ఉండవు, దుస్వప్నాలు ఉండవు, సంకల్పాలన్నీ నెరవేర్తాయి, ఆరోగ్యము, పుష్టి, తుష్టి, సంపద, సంతానము, సౌభాగ్యము కలుగుతుంది. లోకా సమస్త సుఖినో భవంతు.